ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। Yeah, please start Arvind ji, followed by Geeta ji, Sonal ji, and then Renuka ji. अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाघ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीम्। ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं शशिकलधरां वल्लकीं वादयन्तीम्।
ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्ग्रीं सरोजे शशिकलधरां वल्लकीं वादयन्तीम् अह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोधासि बालाम् अह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम् कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालां कह्लाराबद्धमालां नियमितविलसच्चोलितां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालां कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमतां चित्रकोद्भासि भालाम् कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमधां चित्रकोद्भासि बालाम् कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां पल्लकीं वादयन्तीम् कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ॐ ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ॐ ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां
मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालाम् ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपट्टितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाराभद्रमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधु मदां चित्रकोद्भासि बालां ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाघ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रीं सरोजशशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम् ध्यायेयम् उत्तम पुरुष एकवचन अहम ध्यायेयम् let me meditate, and the object of meditation is Shamalangi, Matangi. Matangim also is there. Matangim Shankapatram. So Matangim, I meditate on her. Ratna Pite, on the Pita, the seat which is embedded with Ratna, gems, jewels. Ratna Pite, who is seated on. And Shunvati, Ikaranta Shunvati, it is Shatranta. Sanskrit class we saw Patan Patanto, only Srilinga. Shunvan, Shunvanto, Shunvantaha, Pullinga, Shunvati, Srilinga. So referring to her, who listening to Shuka is parrot. Shuka Kala Patitam, listening to the Shuka, the parrot. They were chanting, so chanting of the Shuka. And Shyamalangim. Shyamalangim
Shyamala color, dark hue color, the one in the of that color complexion. Nyasta ekangrim, angry. Angry is feet. Guru angri padme manaschena lagnam tatakyam tatakyam tatakyam. Angry is pada, feet. Her feet is rested on Saroja. Sara is water. From that, Jayate, which is born, that is lotus. So her feet is rested on a lotus. And Shashi is moon. Shashi Shakala crescent. Dhara, she is Dharati. She is having Dharati. She holds Shashi Kala Dhara, crescent moon on her head, like Shiva. Vallaki Vadayanti. Vadayanti also Shatranta. Vadayanti, Vadayantyo, Vadayantyaha, Vadayanti. All are Dvitiya Vibhakti, because object of meditation. That is Matangi, who is qualified by all the other words. Vallaki Vadayanti, Meena Vadayanti, Matangi, Aham Dhyayeyam. Let me meditate. Kaglara, A Baddha Mala. Mala is Mala, garland. The garland which is Abadda, which is made, which is tied. The flowers which are tied made into a garland, and the flowers are, Kaklara means lily, white lily. So she is wearing a mala, garland of white lilies. Malam. Niyamita vilasat cholikam. Vilasat shining. Niyamita, properly adorned. Vilasat shining. Cholika is vastra. In India also cholika. Cholika means blouse, I think. Cholika. And Rakta Vastram. Rakta, red color dress. Matangim. That is Matangi. Goddess Matangi. Matangi Devi. One of the Dashamahavidya Matangi. Shankapatra holding Shanka in one hand. And Madhura Madhumadam. And she is Madhumadam. Madam is intoxicated by Madhu, by sweet honey. Probably she has drunk some honey and therefore intoxicated. Madhumadam, Matangim, Chitraka Udbhasi Bhala. Bhala is forehead. In Shankata Ashna Stotram also comes Bala. That there comes Bala comes the word. I forgot. Bala, Neta, something, Bala will come in Shankara Nashna Stotra. The 12 names of Ganapati. So Bala is forehead. Chitraka is Balachandra only, no? Balachandra, yes. And what is that? This line. Pratamam Vakratundancha Dvitiyam. एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्काक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथा अष्टकं नवमं बालचन्द्रं च. Balachandra, please. Navamam Balachandram. So one who has in Chandra in their forehead. Bala. Balachandra. Okay. That I think Alpa Prana Bala, Maha Prana Bala. I think Balachandra. Here it is Mahaprana Balachandra. Balachandra. So Bala means it is forehead only. Literally. Is Phala also means the same? P-H-A-L-A? Huh? P-H-A-L-A, Phala. Phala is different. Phala. No, Bala. I mean, I heard somewhere that it is actually Phalachandra, not Bhalachandra. I mean, I have heard Mahaprana Bha, Alpa Prana Bala also. Balachandra means it is crescent moon. Bhala is forehead. Then Phalachandra. That Phala, let us check what is Phalachandra. I mean, why I ask is because my brother's name is Balachandra, but then my mother was saying that it was actually supposed to be Phalachandra, but then we ended up naming as Balachandra. So then I got this doubt. Maybe check Phalachandra.
So Chitraka is Tilaka, Udbhasi, that which is shining in her forehead, Tilaka. That Tilakam, that Sindur Tilaka, what she wears on the forehead. So Tam Devim Matangim Shamalangim Aham Dhyayeham, I meditate. So when we chant, we have to think of the Devi in this form, Murti. Amurtihi becomes a Murti for worship. That's what Upasana is. The one Devi who is all pervasive. She's not different from Brahma. That's what in Vedanta he says. But when we do Upasana, then we have to, then she becomes a Dhyaya Vishaya, object of meditation. Then we have to visualize. This is what visualization. Visualization is not easy. Should be visualized only her at the exclusion of anything else. Visualize her in this form. Then it becomes Upasana. Otherwise, it's just a chanting only. Okay, now the second shloka. It's the sixth, seventh chapter. Which Charitra we are in the Madhyama Charitra. Last chapter was Dhumra Lochana Vada, right? Do you remember? Dhumra Lochana Vada. Last chapter, Dhumra Lochana Vada. And this chapter, it is Chandamunda Vada. Okay. So this is Chandamunda, and after that, Shumba Nishumba will come. Okay, let us chant. Om Rishiruvacha Ajñaptaste tato Daityas Purogamah Ajñaptaste tato Daityas Purogamah. ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः ॐ Purogamah. Yes, Sharanji, that's what I chanted. No, it was not proper. That's why. Okay. Chandamunda Purogamaha. Purogamah. Okay. Yeah. ॐ ऋषिरुवाच आज्ञाप्तास्ते ततो दैत्याश्चण्डमुण्डो पुरोगमाः आज्ञाप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः Yes, Chandamunda, not Chandamundo. चण्डमुण्ड Chaturanga, okay. Chaturanga balopeta yayurabhyudyata yudhaha. Chaturanga balopeta yayurabhyudyata yudhaha. चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः चतुरङ्गबलोपेताययुरभ्युद्यतायुधाः चतुरङ्गबलोपेताययुरभ्युद्यतायुधाः Pala is also means Lalata only. Same meaning only. Bhala, Phala, all mean Lalata. Forehead. Okay. The dictionary Okay. it is given.
Phala. Or Amarkosha, if you see it is there. धन्यवाद Om Rishiruvacha Agyaptaste Tato Daityas Chandamunda Purogamaha Chaturanga Balopeta Yayurabhyudyata Yudhaha. ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यता युधाः आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यता युधाः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ॐ ऋषिरुवाच आज्ञाप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः आज्ञाप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः. You're changing the meter. I also will change some. I mean, Even go away I by thought that. so. Even I thought I had changed the tune. Yes. The Bhagavad Gita tune is Some of the coming. meter is there. So don't confuse me, huh? No, no, no. Agyaptaste. Agyaptaha te. They were ordered. By whom? This Nishumba he ordered in the previous chapter we saw. He Chanda Munda. He Chanda He Munda. Bulaihi. Bagulaihi Parivaritau. Tatra Gachata Gatva Cha Sa Samaniyatam Lugu. Iti he ordered. So therefore ordered Agyaptaha ordered by Nishumba. Then te tataha then Daityaha all the asuras. Chandamunda Purogamaha led by Chanda and Munda. And Chaturanga Bala is force. Upetaha endowed with four divisions. Chaturanga, all the four divisions of the army. Yayuhu means they are ready for fight. Yayuhu litlakara. Abhyuta yudaha with all the ayudas, weapons ready to use, launch, fight. Yayuhu. So they started. They prepared. They started for the war. Ordered by Nishumba. Next shloka. Dadrishuste tato devi mi shaddhasam vyavasthitam. Dadrishuste tato devi mi shaddhasam vyavasthitam. ददृशुस्ते ततो देवी ईषद्धासां व्यवस्थिताम् ददृशुस्ते ततो देवीम् ईषद्धासां व्यवस्थिताम् ददृशुस्ते ततो देवीम् ईषद्धासां व्यवस्थिताम् ददृशुस्ते ततो देवीम् ईषद्धासां व्यवस्थिताम् ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम्
ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् ददृशुस्ते ततो देवीमीशदासां व्यवस्थिताम् ददृशुस्ते ततो देवीमीशदासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने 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 ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने दृशुस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीशदासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ददृशुस्ते ततो देवीमीशदासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने So क्रियापदं ददृशुः दृष्टवन्तः they saw remote past lit lakara it is. Or equivalent will be apashyan they saw. Who saw the army the daityaha. Te devim dadrushuhu they saw the devi tataha then and she was seated on Mahati Kanchane. She was seated on a lion, that is Singasya Upari, Vyavastitam, seated. Ishadhasam. Ishad plus Sandhi. What Sandhi? Hasam. Hasdhatu. So Hakara is Purva Savarna Sandhi. Ishad Has means to laugh. Ishad Has means smile, smiling gently. So her smile is gentle. Hasdhatu. Hasam. Smiling gently, seated on the lion. And where is she? She is on the Shailendra Shringe. Shailana Mindraha is Himalaya. Shaila means stone, mountain. Indra is the king of mountains, Himalaya. And on the peak of the Himalayas and Mahati, and it is golden Kanchane. There, seated on a lion, smiling gently, the Devi was there. And these people, Daityaha, Dadrushahu, they saw her.
ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः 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 ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः ते दृष्ट्वा तां समाधातुम् उद्यमं चक्रुरुद्यताः ते दृष्ट्वा तां समादातुमुद्यमं चक्ररुद्यताः ते दृष्ट्वा तां समादातुमुद्यमं चक्ररुद्यताः ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः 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 ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः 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 आकृष्टचापासिधरास्तथान्येतत्समीपगाः ते दृष्ट्वा तां समादातुमुद्यमं चक्ररुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः उद्यताः इस उपसर्ग यताः उद्यताः ते उद्यताः तां दृष्ट्वा तां देवीं दृष्ट्वा they were उद्यताः ready or excited to fight तां समादातुम् उद्यमं चक्रुः
Samyak adatum, da to give, ada means to take, samadatu means to capture. So Udyamam, they attempted Chakruhu. Chakruhu means Akarot, Akurvan, past tense, remote past. They attempted to capture her, seeing her. And Akrishta Chapa Asidharaha. So Chapa is bow, Asi is sword. So Akrishta Chapa Asidharaha. So Dharaha referring to the people. Anye, other people. Tat Samipaha, they went near. Tasyaha Samipe Gachanti. So Tat Samipaha went near with the Akrishta, with their bows ready and holding swords in their hand. Akrishtas, drawing the swords. So they went near her Chapa means? bow. Okay. Tatakhopam chakaro chairambika tanareen prati. Tatakhopam chakaro chairambika tanareen prati. ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति ततः कोपं चकारो चैरम्बिका तानरीन् प्रति ततः कोपं चकारो चैरम्बिका तानरीन् प्रति ततः कोपं चकारो चैरम्बिकातानरीन् प्रति ततः कोपं चकारो चैरम्बिकातानरीन् प्रति ततः कोपं चकारो चैरम्बिकां तानरीं प्रति ततः कोपं चकारो चैरम्बिकां तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत् तदा. कोपेन चास्या वदनं मषीवर्णमभूत् तदा. कोपेन चास्य वदनं मषीवर्णमभूत्तदा कोपेन चास्य वदनं मषीवर्णमभूत्तदा कोपेन चास्या वदनं मषीवर्णमभूत् तदा कोपेन चास्या वदनं मषीवर्णमभूत् तदा कोपेन चास्य वदनं मषीवर्णमभूत्तदा कोपेन चास्य वदनं मषीवर्णमभूत्तदा कोपेन चास्या वदनं मषीवर्णमभूत्तदा कोपेन चास्या वदनं मषीवर्णमभूत्तदा ततः कोपं चकारो चैरम्बिका तानरीन् प्रति. कोपेन चास्या वदनं मषीवर्णमभूत् तदा. ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्य वदनं मषीवर्णमभूत्तदा ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्य वदनं मषीवर्णमभूत्तदा ततः कोपं चकारो चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मषीवर्णमभूत् तदा ततः कोपं चकारो चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मषीवर्णमभूत् तदा ततः कोपं चकारो चैरम्बिकातानरीन् प्रति कोपेन चास्य वदनं मषीवर्णमभूत्तदा ततः कोपं चकारोच्चैरम्बिकातानरीन् प्रति कोपेन चास्य वदनं मषीवर्णमभूत्तदा ततः
कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा ततः कोपं चकारोच्चैरम्बिकां तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा ततः अंबिका तान् हरीन् प्रति उच्चैः कोपं चकार. Rearrange the words, so the Anvaya would be. Tataha kopam chakara. Chakara means kritavati. Akarot. Uccaihi. Uccaihi kopam chakara. She became very angry, exceedingly angry. Tan. Areen prati. Areen is enemy. Arishabda ikarant. Areen prati. Ambika Devi became angry. Then kopena kim abhavat. Tasyaha vadanam. Kopena cha asyaha. Asyaha, her face. Mashi varnam abut. Mashi means ink, but here Mashi means dark. It becomes very, her face became very dark. Abut. Abut is a lung lakara. Tada. Tada, her face became very dark out of anger. Brikuti kutila tasya lalata palakadrutham. Brikuti kutila tasya lalata palakadrutham. भ्रुकुटीकुटिलात् तस्या ललाटफलकाद्रुतं भ्रुकुटीकुटिलात् तस्या ललाटफलकाद्रुतम् भ्रुकुटीकुटिलात्तस्या ललाटफलकादृतम् भ्रुकुटीकुटिलात्तस्या ललाटफलकादृतम् भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् भ्रुकुटीकुटिलातस्य ललाटफलकादृतम् भ्रुकुटीकुटिलातस्य ललाटफलकादृतम् काली करालवदना विनिष्क्रान्तासि पाशिनी. काली करालवदना विनिष्क्रान्तासि पाशिनी. कालीकरालवदना विनिष्क्रान्तासि पाशिनी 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 भ्रुकुटी कुटिला तस्या ललाटफलकाधृतम्. काली करालवदना विनिष्क्रान्तासि पाशिनी. भ्रुकुटीकुटिलात् तस्या ललाटफलकाद्रुतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटीकुटिलात् तस्या ललाटफलकाद्रुतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम्
काली करालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटी कुटिलात्तस्या ललाटपलकाद्धृतम् काली करालवदना विनिष्क्रान्तासि पाशिनी भ्रुकुटी कुटिलात्तस्या ललाटपलकाद्धृतम् काली करालवदना विनिष्क्रान्तासि पाशिनी Kali Karalavadana Vinishkranta. So Devi became very dark, her face became very dark. So when then Bru means eyebrow. Prakuti, then when out of anger, then when the eyebrows becomes kutila, crooked, that is how the glance, the way she looked, so the anger could be seen that the eyebrows are kutila, curved. So then tasya lalata palakat, from the forehead of the Devi, Dhrutam, immediately Kali is Kali Devi, with a Karala Vadanam, with a face which is Karalam, which is fierce, fearful, which is dreadful. Vinishkranta came out with Asi and Pasha. Asi Pashini. Asi is sword, Pasha means nose. Vinishkranta emerged from the forehead of the Devi. It means manifestation of her anger in the form of the Kali, Ugra Devata, came out from that forehead. She became very angry. So that is Kali, appeared. Vichitrakatvangadhara naramala vibhushana. Vichitrakatvangadhara naramala vibhushana. विचित्रखट्वाङ्गधरा नरमाला विभूषणा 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 द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा. द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा. द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा द्वीपी चर्मपरिधाना शुष्कमांसाति भैरवा द्वीपी चर्मपरिधाना शुष्कमांसाति भैरवा द्वीपि चर्मपरिधाना शुष्कमांसाति भैरवा द्वीपि चर्मपरिधाना शुष्कमांसाति भैरवा द्वीपि चर्मपरिधाना शुष्कमांसाति भैरवा द्वीपि चर्मपरिधाना शुष्कमांसाति भैरवा विचित्रकट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्कमांसाति भैरवा
विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्कमांसातिभैरवा विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्कमांसातिभैरवा Dvipi, P is not Dirgha. Dvipi. ओके विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधान शुष्कमांसातिभैरवा विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्कमांसातिभैरवा विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरिधान शुष्कमांसातिभैरवा विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरिधान शुष्कमांसातिभैरवा अतिविस्तारवदना जह्वा ललनभीषणा अतिविस्तारवदना जह्वा ललनभीषणा अतिविस्तारवदना जिह्वाललनभीषणा अतिविस्तारवदना जिह्वाललनभीषणा अतिविस्तारवदना जिह्वा ललनभीषणा अतिविस्तारवदना जिह्वा ललनभीषणा अतिविस्तारवदना जिह्वाललनभीषणा अतिविस्तारवदना जिह्वाललनभीषणा अतिविस्तारवदना जिह्वाललनभीषणा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा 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 अतिविस्तारवदना जह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा अतिविस्तारवदना जिह्वाललनभीषणा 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 निमग्ना रक्तनयना नादापूरितदिङ्मुखा
Digmukha. Dik becomes Sandhi. So Digmukha. Okay. These are the description of the Kali. Karalavadana, Kali, Nishkranta. So these two shlokas describe it. Each one you can see it's all Srilinga Shabda. Akaranta. Vichitra Katvangadara. Naramala Vibhushana. Dvipi Charmat Paridhana. All describing Kali. So she was holding Vichitra. Vichitra means that which is Vichitram, wonderful. Yeah, a staff she was holding. Narabala Vibhushana, wearing a mala. She's ornamented with the mala, the garland of Nara, human beings, skulls. Naramala. Dvipi Charpa. Dvipi Charma. Charma means skin. Dvipin. Nakaranta Shabda. Dvipino, Dvipinaha, tiger. So, Paridhana, she covered, that is, covered her body in tiger skin, and her body was Shushka Mamsa. Mamsa is Shushka. It has become very dry or very thin. Her body was her body was thin. She was looking terrible with the thin body. And the Shushka Mamsa, the flesh has become dry in her body. Ati Vistara Vadana. So Vadana, the mouth is open, wide open, Vistara. Jikhwa Lalana Bhishana, Jikhwa, the tongue. Lalana Bhishana, with the tongue, it is Lalana, lolling out tongues. She protrudes her tongues, right? Lalana Bhishana. Nimagna Arakta Nayana. So Nayanam is eyes. So Nayanam is Napumsakalinga. But here it describes Kali, therefore it's Srilinga. So her eyes are completely red. Nimagnam, immersed, submerged, Nimagna. It means her Arakta, completely darkened eyes. She has. Nada Purita Digmuka, all the directions are filled with her roaring voice. Digmuka, all directions are filled with her roars. She emerged. Nishkrantasi Pashini, as said before. Now, Savegena Bhipatita Ghatayanti Mahasuran. Savegena Bhipatita Ghatayanti Mahasuran. सावेगेनाभिपतिता घातयन्ति महासुरान् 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 सावेगनाभिपतिता घातयन्ति महासुरान् सावेगेनाभिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सैन्ये तत्र सुरारीणाम् अभक्षयतु तद्बलम् सैन्ये तत्र सुरारीणाम् अभक्षयतु तद्बलम् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम्
सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् अभक्षयत तद्बलम् अभक्षय ओके तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् सा वेगेनाभिपतितां घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सा वेगेनाभिपतितां घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् अभक्षयत तद्बलम् अभक्षयत तद्बलम् घातयन्ति. Whenever you see gata, it is handatu. Ha has become gakara. Gakara replaced by fourth letter of gakara. Tam gatayati antikam. Gita also is there. Gatayanti. Handatu hanti hataha ghnanti. In fact, latlakara ghnanti gakara. So it's an indication. Gakara means handatu. Sa, that is Kali, Vegena Abhipatita. Vegena quickly Abhipatita fell upon Mahasuran on the Mahasuras and Gatayanti, killing them. Sainya Tatra, then in the Sainya, then Surarinam, Suranam Ari, enemies of the Devas, that is Asuras. Tesham Balam Tadbalam, army, she devoured Abakshayata. Dhatu Bakshadatu, 10th conjugation. Abakshayata, Abakshayata, Abakshayanta. Atmanepadi. Abakshayata, Sa Abakshayata, she consumed, devoured. Then Parishnigraham Koshagragi Yoda Ghanta Samanvitan. Parishnigrahan Koshagrahi Yodha Ghanta Samanvitan. पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि योद्धघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि योद्धघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् पार्ष्णिग्राहाङ्कुशग्राहि
अंकुशग्राहि योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् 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 पार्ष्णिग्राहाङ्कुशग्राही योधघण्टा समन्वितान् समाधायैकहस्तेन मुखे चिक्षेपवारणान् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् समादायैकहस्तेन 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 मुखे चिक्षेपवारणान् पार्ष्णिग्राहाङ्कुशग्राही योधघण्टा समन्वितान् योधघण्टा समन्विता, one word. So पार्ष्णिग्राह अंकुशग्राही, then पार्ष्णिग्राह अंकुशग्राही योधघण्टा समन्वितान्. So समादाय सम्यक् आदाय अस्तेन मुखे चिक्षेप वारणान्. Varanan is elephants. Mukhe is mouth. So see, just chikshepa through, put everything, all elephants together, catching astena by hand into her mouth, and along with Parshnigraha. That is, Parshnigraha means the one who rides on the horses, horse riders. Ankushagraha, Ankusha is used by the mouths to control the elephants, the elephant mouths also. Then Yodhagantan, all the Veeras, warriors, fighters. Yodhagantan, Samanvitan, all the infantries. And also all the warriors, all people. She just threw into her mouth, that is Kali, the fierce goddess.
She tossed everything into her mouth. She swallowed. Varana, and Varana is Karin. Chikshepa, remote past. Kshipdhatu, Kshipati. Kshepana Muke. Kshepanam, she flung into her mouth. It means she swallowed, devoured all. The armies having all the 4 divisions along with the Asta elephants, Samudaya, Samyak Adaya, Ekastena in one hand. She just threw everything. She flung everything into her mouth. She devoured. Then 11th shloka. This is also a small chapter only. We will see. We will see from the 11th shloka in the next class. Okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. धन्यवाद शरण Dhanyavadaha. जी. धन्यवाद जी. Thank you. I hope you're feeling well. You're coughing, Sharanji. That dry cough, yeah, it's okay. All right. Okay.